नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्वरम्। नमः कालाग्निरूपाय कृतान्तक नमो नमोऽस्तु ते। नमस्ते कोटराक्षाय दुनिरीक्षाय वै नमः। नमो षोडशाय षोडाशा भीषणाय करालिने। नमस्ते सप्तभक्षाय वरदमुखी नमो नमोऽस्तु ते। सूर्यस्पुत्र नमस्ते नस्तु भास्करे भयदायक। अधो दृष्टे नमस्तुभ्यं वपुंश्याम नमो नमोऽस्तु ते। नमो मन्दगते तुभ्य निष्ठुराय निप्रभाय। तपसा दग्ध देहाय नित्ययोगिरथाय च। नमस्ते ज्ञाननेत्राय काष्ठपत्रजसूनवे। तुष्टो ददासि वैराज्य रुष्टो हरसि तत्क्षणात्। देवासुरमनुष्याश्च परस्परैः सम्प्रथ। त्रयो विपलोका सर्वे द्याळमूलव्रजन्ति च। ब्रह्मा शक्यो यमश्चैव विष्णोऽयं सप्तार्क। राजबीभ्याश्च ते सर्वा तव दृष्ट्या विलोकितः। देशानगरग्रामाश्च दैपाल्यवाद्ययस्तथा। राजा दृष्ट्याय तु ये दृष्ट्या क्षयं गच्छति तत्क्षणात्। पुसन्द कुरु मे सारे वराधिकारं तवाश्रित। सारे कृत्मस्तापरां सर्वभूतहिताय च। इति दशरथकृत श्री शनैश्चर स्तोत्रं सम्पूर्णम्।